तमादित्यावरणन्तमसः परस्तात्त्वमेव विदित्वा निर्मितु मे तिरान्यः बन्धा विद्यते यनाय प्रजापति शरति गर्भे अन्तर्जायमानो बहुधा विजायते स्यायो परिपश्यन्ति धीरा तस्मिन्नः दशोर्भुवनानि विश्वा जो देवेभ्य आदपति जो देवानां पुरोहितः जनयन्तो देवा अग्रे तदब्रुवन्यस्त्वैव ब्राह्मणो विद्यास्य देवा असन्वसे श्रेष्ठते लक्ष्मी च पत्न्या महोरात्रे सर्वे नक्षत्राणि रूपमसिनो व्यातं मा इदन्निका ॐ मयिकाण सर्वलोकं मयिकाण हरिः ॐ मा आसो शेषानो मृगो नवीं बृहस्पति परिधीयारधे नक्षो मित्राङ्कपबाधमानः प्रभञ्जन्तसेना प्रमृढो योधाजयन्नस्माकमेद्यविदारदानं वनविज्ञायस्तवीरः ब्रवीरः सहस्वानवादी सहमान उग्र अभिवीरो अभिश्वासहो गोविदं वज्रबाहुं जयन्तमर्मप्रमिडन्तमोजस् हिमकुं सजाता अनुवीरय त्वमिन्द्रकुं सगाय अनुसगुरवद्वं मा अभिगोत्राणि सहदागाहमानोदयो वीर शतमन्योरिन्द्रः दुष्यवनः वृतनाकादयुजोस्माककुं सेना अवत्सु प्रयुत्सो इन्द्र आसान्नेता बृहस्पति दक्षिणाजज्ञः पुर एतु सोम देवसेनानां विभञ्जन्ति नां जयन्ति मरुतो जयन्तु इन्द्रस्य विष्णो वरुणस्य राज्ञां मरुता साधुग्रं महाभरसां भुवनस्य वारागो देवानां जयतामुदस्ता अस्माकमिन्द्रः समृद्धे गोधरे अस्माकं यजानिकवसा जयन्तो अस्माकं वीरा उदरे भवन्तु स्मा उदेव अवदाहवे गो अभिकाञ्चितं प्रतिरोभयन्ति गृहाणाङ्गान् परिप्रेः अभिप्रेः सौगन्धेन मित्रास्तमसा सजन्तं सिद्धे गच्छाभिजपद्यस्वमानिकञ्जनोचिका प्रेता जयता नरा इन्द्रवासार्मचक्षतो ग्रावः छन्दोबाहो नाद्यायता सदा असौजा सेना मरुतः परेखां व्यतीन ओजसा पतमानाताङ्गुहततमसा भवते जलामि अन्यो अन्यनजानना चन्द्रबाणाः सम्पदन्ति कुमार विशिखा इव तन्न इन्द्रो बृहस्पतिरजेः सर्वचक्षतो